श्रीमद्भागवते चतुर्थ स्कंधे अत अष्टादशोऽध्यायः मैत्रेय उवाच इत्थं प्रथमभिष्ठूय पृषा प्रस्फुरिताधरं पुनराहावनिर्भीता संस्तभ्यात्मानमात्मना संनियच्छाभि भूमन्युं निबोधश्रावितं च मे सर्वतः सारमादत्ते यथा मधुकरो बुधः अस्मिन् लोके तवामुष्मिन् मुनिभिस्तत्त्वदर्शिभिः दृष्टा योगा प्रयुक्ताश्च पुंसां श्रेयःप्रसिद्धये तानातिष्ठति यः सम्यक् उपायान् पूर्वदर्शितान् अवरश्रद्धयोपेत उपेयान् विन्दतेञ्जसा ताननादृत्ययो विद्वान् अर्थानारभते स्वयं तस्य व्यभिचरन्त्यर्थाः आरब्धाश्च पुनः पुनः पुरा सृष्टा ह्योषधयो ब्रह्मणाया विशाम्पते भुज्यमाना मया दृष्टाः असद्भिरधृतव्रतैः अपालितानादृता च भवद्भिर्लोकपालकैः चोरीभूतेऽथ लोकेऽहं यज्ञार्थेऽग्रसमोषधीः नूनं तावीरुदक्षिणाः मयि कालेन भूयसा तत्र योगेन दृष्टेन भवानादातुमर्हति वत्सं कल्पय मे वीर येनाहं वत्सला तव दोक्षे क्षीरमयान् कामान् अनुरूपं च दोहनम् दोग्धारं च महाबाहो भूतानां भूतभावन अन्नमीप्सितमूर्जस्वद्भगवान् वाञ्छते यदि समां च कुरु मां राजन् देववृष्टं यथा पयः अपर्तावपि भद्रं ते उपावर्तेत मे विभो इति प्रियं हितं वाक्यं भुव आदाय भूपतिः वत्सं कृत्वा मनुं पाणौ अदुहत्सकलौषधीः तथा परे च सर्वत्र सारमाददते बुधाः ततोऽन्ये च यथा कामं दुदुः पृथुभावितां ऋषयो दुदुहुर्देवीम् इन्द्रियेष्वतसत्तम वत्सं बृहस्पतिं कृत्वा पयश्चन्दोमयं शुचि कृत्वा वत्सं सुरगणा इन्द्रं सोममदुदुघन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः दैतेयादानवा वत्सं प्रह्रादमसुरशभं विधायादुदुघन् क्षीरम् अयपात्रे सुरासवं गन्धर्वाप्सरसो दुच्छन् पात्रे पद्ममये पयः वत्सं विश्वावसुं कृत्वा गान्धर्वं मधुसौभगं वत्सेन पितरोर्यम्ना कव्यं क्षीरमदुच्छत आमपात्रे महाभागाः श्रद्धया श्राद्धदेवताः प्रकल्प्य वत्सं कपिलं सिद्धा सङ्कल्पनामयीं सिद्धिं लभसि विद्यां च ये च विद्याधरादयः अन्ये च मायिनो मायाम् अन्तर्धानाद्भुतात्मनां मयं प्रकल्प्य वत्सं ते दुदुहुर्धारणामयीं यक्षरक्षांसि भूतानि पिशाचापिशिताशनाः भूतेश वत्सा दुदुः कपाले क्षतजासवं तथाह यो दन्दशूकाः सर्पा नागाश्च तक्षकं विधाय वत्सं दुदुः बिलपात्रे विशम्पयः पशवो यवसं क्षीरं वत्सं कृत्वा च गोवृषम् अरण्यपात्रे चादुच्छन् मृगेन्द्रेण च दंष्टृणः क्रव्यादा प्राणिन क्रव्यं दुदुः स्वे कलेवरे सुपर्णवत्सा विहगाः चरं चाचरमेव च वटवत्सा वनस्पतयः पृथग्रसमयं पयः
गिरयो हिमवद्वत्साः नानाधातून् स्वसानुषु सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पयः सर्वकामदुगां पृथ्वीं दुदुः पृथुभाविताम् एवं पृत्वादय पृथ्वीम् अन्नादास्वन्नमात्मनः दोहवत्सादिभेदेन क्षीरभेदं कुरुद्वः ततो महीपतिप्रीतः सर्वकामदुगां पृथुः दुहितृत्वे चकारे मां प्रेम्णा दुहितृवत्सलः चूर्णयन् स्वधनुष्कोट्या गिरिकूटानि राजराट् भूमण्डलमिदं वैन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वैन्यः प्रजानां वृत्तिदपिता निवासान् कल्पयाञ्चक्रे तत्र तत्र यथार्हतः ग्रामान् पुरपत्तनानि दुर्गाणि विविधानि च घोषान् व्रजान् सशिविरान् आकरान् खेटखर्वटान् प्राकृथोरिह नैवैषा पुरग्रामादिकल्पना यथा सुखं वसन्ति स्म तत्र तत्राकुतो भयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजयेष्टादशोऽध्यायः।